विश्वेशं सच्चिदानन्दं वन्देऽहं योऽखिलं जगच्चरीकर्तिबरीभर्ति सञ्जरीहर्ति लीलया वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तर्हि अस्माभिः पूर्वस्मिन् वर्गे मङ्गलाचरणं पठितमस्ति। मया मङ्गलाचरणं किमस्ति? मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति मङ्गलाचरणमस्ति। अस्य सरलार्थः अस्ति मया भट्टोजीदीक्षितेन मुनित्रयं नत्वा तद वचनानि विचिन्त्य इयं बुद्धिस्था वैयाकरणसिद्धान्तकौमुदी लिख्यते इति सरलार्थः अस्ति। अत्र केचन प्रश्नाः आसन्, तेषाम् उपरि विचारः कृतः, प्रश्नानां समाधानं कृतम्। तदनन्तरं वर्णसमाम्नायः अस्ति। 14 सूत्राणि सन्ति। आ इ उण् रि लृक् ए ओं ऐ औच् हयवरट् लण् यमगणनं झफै घढ धष् जब गड दश खा फा छ ठ था च ट तौ कपय श श सर हल इति 14 सूत्राणि सन्ति। अस्य वर्णसमाम्नायस्य का आवश्यकता अस्ति? किमर्थं वर्णानाम् उपदेशः कृतः? महाभाष्ये पस्पशाह्निके अयं प्रश्नः कृतः अस्ति। किमर्थः वर्णानाम् उपदेशः? तर्हि प्रत्याहार निर्माणाय, प्रत्याहार प्रक्रिया संपादनाय अस्य वर्णसमाम्नायस्य उपयोगिता अस्ति। एकं प्रसिद्धं सूत्रमस्ति इको यणचि। तत्र इक् यण् अच् इति त्रीणि पदानि सन्ति। इक् पदेन केषां ग्रहणं, यण् पदेन केषां ग्रहणं, अच् पदेन केषां ग्रहणम् इति ज्ञानं वर्णसमाम्नायेनैव भवति। अग्रे सूत्रम् आगमिष्यति, तत्र वदिष्यामः। तस्मात् प्रत्याहार निर्माणाय वर्णसमाम्नायस्य उपयोगिता अस्ति। वर्णसमाम्नायं विना प्रत्याहार प्रक्रिया न संभवति। तस्मात् एतेषां सूत्राणाम् आवश्यकता अस्ति। वर्णसमाम्नाय विषये केचन प्रश्नाः सन्ति। एकः प्रश्नः अस्माभिः पूर्वं पठितः अस्ति। अत्र संधि कार्यं कुतो न? आ इ उण् इति सूत्रमस्ति। आ इ अनयोर्मध्ये गुणः प्राप्तः अस्ति। यथा उपेन्द्रः, उप इन्द्रः। आ इ अस्ति चेत् एकारः भवति उपेन्द्रः। गणेशः, गण ईशः, गणेशः, खगेशः, नरेशः। तर्हि अत्र गुणः कुतः न? तथैव रि लृक् इति सूत्रमस्ति। रि लृ अनयोर्मध्ये अकः सवर्णे दीर्घः इति सूत्रेण दीर्घः प्राप्तः अस्ति। सः दीर्घः कुतः न? एवमेव ए ओं
अत्र एकारस्य स्थाने अय आदेशः प्राप्तः अस्ति, सः कुतः न। एवमेव ऐ औच् इत्यत्र ऐकारस्य स्थाने आय आदेशः प्राप्तः अस्ति, सः कुतः न इति। एवं रूपेण चतुर्षु सूत्रेषु संधि कार्यं प्राप्तमस्ति, किन्तु तदत्र न दृश्यते। अतः प्रश्नः भवति अत्र संधिः कुतः न। कारणम् इको यणचि अकः सवर्णे दीर्घः एचो यवायावः त्रिषु अपि सूत्रेषु विकल्पः नास्ति। नित्यम् एतैः सूत्रैः कार्यं क्रियते। तस्मात् प्रश्नः अस्ति। विकल्पः स्यात् तर्हि अस्माभिः वक्तुं शक्यते विकल्पः अस्ति, अतः वैकल्पिकं रूपम् अस्ति इदं, किन्तु विकल्पस्तु नास्ति। नित्यं कार्यं क्रियते तर्हि कुतः न इति प्रश्नः आसीत्। तस्य अस्माभिः समाधानं पठितं। येषु सूत्रेषु संहितायाः अविवक्षया न संधि कार्यम्। यत्र संहिता भवति तत्रैव संधि कार्यं भवति। संहिता न भवति चेत् संधि कार्यमपि न भवति। संहिता कुत्र कुत्र भवति तर्हि एकपदे अवश्यं संहिता भवति, धातुपसर्गयोः मध्ये अवश्यं संहिता भवति, समासे अवश्यं संहिता भवति, किन्तु वाक्ये संहिता विवक्षाधीना अस्ति। अतः यदा विवक्षा क्रियते तदा संहिता तिष्ठति, तदा संधि कार्यं भवति। विवक्षा न क्रियते चेत् संहिता न तिष्ठति, संधि कार्यं न भवति। अतः पठाम्यहं, पठामि अहम्, अत्र पठामि अहम् इकारस्य स्थाने युको यणचि इति सूत्रेण यणादेशः प्राप्तः अस्ति। तस्मात् यदि यः वक्ता अस्ति सः संहितायाः विवक्षां करोति चेत् यणसन्धिः भविष्यति, तेन पठाम्यहम् इति रूपं भवति। किन्तु सः यदि संहितायाः विवक्षां न करोति चेत् संधि कार्यं न भविष्यति, तेन पठामि अहम् इति प्रयोगः भवति। तस्मात् उभयथा अपि प्रयोगः साधुः अस्ति। पठाम्यहम् इति प्रयोगः अपि साधुः, पठामि अहम् इति प्रयोगः अपि साधुः, अहं पठामि इति प्रयोगः अपि साधुः। तस्मात् वाक्ये संहिता विवक्षाधीना भवति, वक्तुः इच्छाधीना भवति। वक्तुः इच्छा अस्ति चेदेव भविष्यति, अन्यथा न भवति। एवं आ इ उण् इदम् एकं वाक्यमस्ति। कथं वाक्यमस्ति तर्हि आ इति एकं पदमस्ति, इ इति एकं पदमस्ति, उ इति एकं पदमस्ति। त्रीणि पदानि सन्ति। पदानां समूहः यः भवति तदेव वाक्यम् इत्युच्यते। तस्मात् आ इ उण् इदम् एकं वाक्यं, ऋ लृक् इति एकं वाक्यं, ए ओङ् इति एकं वाक्यम्, ऐ औच् इति एकं वाक्यम्। एतानि वाक्यभूतानि सन्ति। वाक्ये तु संहिता विवक्षाधीना भवति। अतः अत्र यः उपदेष्टा अस्ति एतेषां सूत्राणां, तेन अत्र संहितायाः विवक्षा न कृता, एवं च संहितायाः अभावात् अत्र संधि कार्यम् अपि न जातम् इति स्थितिः अस्ति। अधुना अत्र अपरः प्रश्नः अस्ति। यदा अस्माभिः उच्यते अकारं वदति, इकारं वदति, अकारं लिख, इकारं लिख एवमुच्यते न? तस्मात् संस्कृतं यदा वयं वदामः, लिखामः, व्यवहरामः, तर्हि पदस्यैव प्रयोगः कर्तव्यः। रामः गच्छति, रामः गच्छति। रामः इति एकं पदमस्ति, गच्छति इति अपरं पदमस्ति। तस्मात् पदस्यैव प्रयोगः अस्माभिः क्रियते। यदि कश्चित् वदति राम
गच्छति तर्हि अयम् असाधुः प्रयोगः अस्ति। राम इति पदं नास्ति। अपदस्य प्रयोगः न कर्तव्यः। पदं किं भवति? सुबन्तं वा भवति, तिङन्तं वा भवति। रामः, रामौ, रामाः, रामं, रामौ, रामान्, रामेण, रामाभ्यां, रामये एवं 21 रूपाणि सन्ति। तेषु एव कस्यचित् प्रयोगः कर्तव्यः। विभक्ति रहित प्रयोगः यदि क्रियते चेत् सः प्रयोगः असाधुः भवति। तस्मात् सविभक्तिकः एव निर्देशः कर्तव्यः। रामः गच्छति, रामौ गच्छतः, रामाः गच्छन्ति। कश्चित् वदति राम गच्छति, राम गच्छतः, राम गच्छन्ति एवं प्रकारेण वदति चेत् सः प्रयोगः असाधुः अस्ति। कारणम् अपदस्य प्रयोगः कर्तुं न शक्यते, नियमः अस्ति। न हम वक्तुमपि न शक्यते, लेखितुमपि न शक्यते। भवान् अपदं लिखति चेत् भवतां सः लेखः अशुद्धः भवति। तस्मात् आ, इ, उ, कुत्रापि विभक्तिः नास्ति। रि, लृ, क, ए, ओं, ऐ, औच, ह, य, व, र, ट, ल, ण कस्मादपि वर्णात् परा विभक्तिः नास्ति। विभक्तिरहितस्यैव प्रयोगः अस्ति, किन्तु विभक्तिरहितः प्रयोगः क्रियते चेत् असाधुः अस्ति। किन्तु असाधुत्वमपि वक्तुं न शक्यते। तस्मात् अत्र एतेभ्यः वर्णेभ्यः विभक्तिः कुतः न इति प्रश्नः अस्ति। एवं आहा, इहि, उहु, उणा एवं कर्तव्यमासीत्। अस्माभिः लिख्यते न अकारः, इकारः, उकारः। कारप्रत्ययस्य प्रयोगः न क्रियते चेदपि अह, इहि, उहु, कः। तस्मात् विभक्ति कुतः नास्ति अत्र। एकस्मादपि वर्णात् विभक्तिः नास्ति। अयं द्वितीयः प्रश्नः अस्ति। वर्णेभ्यः विभक्त्युत्पत्तिः कुतो न। वर्णेभ्यः विभक्त्युत्पत्तिः कुतः न। यत्र अन्या विभक्ति न भवति तत्र प्रथमा एकवचनं तु भवत्येव। तस्मात् द्वितीया भवितुं नार्हति, कुतः कर्म नास्ति। तृतीया करणे भवति, चतुर्थी संप्रदाने भवति। तर्हि कर्मादिकं नास्ति, तर्हि द्वितीया विभक्ति तृतीया विभक्ति तु भवितुं नार्हति, किन्तु प्रथमा विभक्तिस्तु भवेत्। प्रथमा विभक्तिः एकवचनम् अवश्यं भवेत्। यत्र अन्या विभक्ति न भवति तत्र प्रथमा भवति। तस्मात्
अवश्यम अत्र प्रथमा विभक्ति भवेत् किंतु सा न दृश्यते, तस्मात् अत्र विभक्ति प्रयोगः कुतः नास्ति। प्रश्नः लिखितः। अस्य समाधानं पश्यन्तु। एवं स्थितिः अस्ति, यदा वयम् अनुकरणं कुर्मः तदा एकम् अनुकार्यं भवति, एकम् अनुकरणं भवति। यथा मया लिखितम् आ इ उण्, एतद् मया लिखितम्, एतद् दृष्ट्वा भवद्भिः स्वपुस्तके लिखितं, तस्मात् भवद्भिः यत् लिखितं तद् अनुकरणम् अस्ति, इदं च अनुकार्यम् अस्ति। हिंदी भाषा में बोलते वो कॉपी करना, ये अंग्रेजी में और हिंदी में नकल करना। कहीं लिखा है उसी को लिखना। तो यत् लिखितम् अस्ति पूर्वतः तद् अनुकार्यं भवति, तद् दृष्ट्वा यद् अस्माभिः लिख्यते तद् अनुकरणं भवति। तर्हि यत्र अनुकरणं क्रियते तत्र यद् अनुकरणं भवति तस्मात् विभक्ति प्रयोगः कर्तुमपि शक्यते, नैव कर्तुं शक्यते, उभयथा अपि व्यवस्था अस्ति। अनुकरणं यदस्ति, यदस्माभिः अनुकरणं क्रियते तत्र अनुकरणात् विभक्तिः कर्तुमपि शक्यते, विभक्तिः अकर्तुमपि शक्यते। चतुर्दश सूत्रेषु वर्णाः सन्ति, एते अनुकरणभूताः सन्ति। प्रयोगस्थ वर्णानाम् अनुकरणानि सन्ति। वर्णानां तु वेदेषु वर्णानां तु प्रयोगः अस्त्येव, तद्दृष्ट्वा एव एतेषां विशेषक्रमेण लेखनम् अस्ति। अथवा वेदे प्रयुक्तानां वर्णानाम् अनुकरणभूताः एते वर्णाः सन्ति। अनुकरणस्थले विभक्तेः प्रयोगः अपि भवति, नैव प्रयोगः भवति। यथा पश्यन्तु, भूसत्तायाम् इति धातुपाठे लिखितमस्ति, भूसत्तायाम्। अत्र भूः इति लिखितं नास्ति, भूसत्तायाम् इति लिखितमस्ति। पुनः भगवतः पाणिनेः एव अपरं सूत्रमस्ति, भुवो बुक् लुङ् लिटो। भूसत्तायाम् अयमपि प्रयोगः भगवतः पाणिनेः अस्ति। पुनः भुवो बुक् लुङ् लिटोः अयमपि प्रयोगः भगवतः पाणिनेः अस्ति। अस्य अर्थः अस्ति भूः इति शब्दस्य सत्ता अर्थः अस्ति। तस्मात् अत्र वस्तुतः प्रथमा विभक्ति अपेक्षिता अस्ति, भूः सत्तायाम्। भूः इति शब्दस्य सत्ता इत्यर्थः अस्ति, अथवा सत्तार्थस्य वाचकः अस्ति भूः शब्दः। तस्मात् तत्र प्रथमा विभक्ति अपेक्षिता अस्ति न वा? किन्तु कुत्रापि नास्ति भूसत्तायाम् एद वृद्धौ डुक्रियकरणे डुप्चस्पाके कुत्रापि विभक्ति प्रयोगः। धातुपाठे धातोः परम् आचार्येण विभक्ति प्रयोगः न कृतः।
किंतु सूत्रे भुवः अत्र भूधातोः षष्ठी विभक्तौ इदं रूपम् अस्ति। अस्य भुवः इत्यस्य अर्थः अस्ति भूधातोः भुगागमः भवति लुङि लिटि च, बभूव अभूवन्। तस्मात् एकेनैव आचार्येण प्रयोगः कृतः अस्ति, एकत्र विभक्ति अस्ति, एकत्र विभक्ति नास्ति। आचार्येण प्रयोगे यः भूधातुः अस्ति तस्य अनुकरणं कृतमस्ति, तर्हि तेन उभयथा अपि प्रयोगः कृतः। भू निर्विभक्तिकः अपि प्रयोगः कृतः, भुवः इति सविभक्तिकः अपि प्रयोगः कृतः। इदमेव सूचयतु यत् अनुकरणस्थले यदि भवन्तः अनुकरणं कुर्वन्ति चेत् अनुकरणात् विभक्तिः क्रियते चेदपि सः प्रयोगः साधु भवति, विभक्तिः न क्रियते तदानीमपि सः प्रयोगः साधु भवति। अतएव एते चतुर्दश सूत्रेषु ये वर्णाः सन्ति ते अनुकरणभूताः सन्ति। अनुकरणस्थले विभक्ति प्रयोगः न क्रियते चेदपि दोषः न भवति, तस्मात् न क्लेशः। किंतु एवं कथम उभयथा अपि साधुत्वं कथम? तर्हि एवम् अस्ति, विभक्तिः कस्मात् भवति? प्रातिपदिकात् भवति। यस्य प्रातिपदिक संज्ञा भवति तस्मादेव विभक्तिः भवति। भवति एवं चिन्तयन्तु, वेदे भवति इति प्रयोगः अस्ति, तत्र भूधातोः प्रयोगः अस्ति, तस्यैव अनुकरणं कृतम् आचार्येण भूसत्तायाम् इति, और अत्रापि तस्यैव अनुकरणमस्ति भुवो भुग् लुङ् लिटो। तर्हि अयं भूशब्दः प्रयोगस्थभूधातोः बोधकः अस्ति। तत्र अनुकरण अनुकार्ययोः मध्ये अभेदः स्वीक्रियते इति एकः पक्षः अस्ति, भेदः स्वीक्रियते इति अपरः पक्षः अस्ति। यदा अनुकरण अनुकार्ययोः मध्ये अभेदः स्वीक्रियते तदा विभक्तिः न भवति, यदा भेदः स्वीक्रियते तदा विभक्तिः भवति। आप लोग कभी पढ़े होंगे शक्ति शक्तिमतोः अभेदः, शब्दार्थयोः अभेदः। विष्णुं पश्यति, विष्णुं लिख, विष्णुं लिख। अतः विष्णु शब्द से अर्थः कः अस्ति? विष्णुं लिख। विष्णुं लिखनं विष्णु शब्दं लिख, अर्थः लेखितुं शक्यते वा? अर्थः तु लेखितुं न शक्यते। विष्णुं पूजय, अत्र शब्दस्य पूजा न क्रियते, अर्थस्य पूजा क्रियते। तर्हि कदाचित् शब्दः शब्दार्थे प्रयुज्यते, कदाचित् अर्थे प्रयुज्यते, तस्मात् शब्दार्थयोर्मध्ये अभेदः अङ्गीक्रियते। तो अनुकरण अनुकार्ययोः मध्ये यदा अभेदः भवति तदा अनुकरणस्य प्रातिपदिक संज्ञा न भवति। अनुकरण अनुकार्ययोः मध्ये यदा अभेदः अङ्गीक्रियते तदा अनुकरणस्य प्रातिपदिक संज्ञा न भवति। प्रातिपदिक संज्ञा विधायकं सूत्रं किमस्ति? अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम्, अर्थवदधातु रप्रत्ययः प्रातिपदिकम्। तत्सूत्रानुसारम् अर्थवत् शब्दस्य प्रातिपदिक संज्ञा भवति। कस्य प्रातिपदिक संज्ञा भवति? अर्थवत्। अर्थवान् कः भवति? अर्थवान् कः भवति इत्युक्ते यः शक्त्या लक्षणया वा अर्थबोधकः भवति सः अर्थवान् भवति। शक्त्या लक्षणया वा अर्थबोधकः भवति
सः अर्थवान् भवति। दूसरे दृष्टांत से समझिए, जैसे हम लोग वर्णमाला वाली पुस्तक देखी है आप लोगों ने। वर्णमाला का के आगे कबूतर का फोटो छपा होता है, खा के आगे खरगोश का फोटो छपा होता है। तो वो जो सिखाते हैं उसको, वो कबूतर का फोटो देखता है, तो वो तो कबूतर नहीं है, लेकिन उससे वो बाहर जो उड़ रहा है उसका बोध हो जाता है, क्योंकि उसी का ही चित्र छवि यहां पर लगाया है। तो अनुकरण उसी छवि की तरह है। तो उसी तरह की डिजाइनिंग देख के वो उसको समझ जाता है, उसका कुछ भी अर्थ नहीं उस फोटो का, लेकिन आकार उसी की तरह है। तस्मात् सः तत्सदृशम आकारं पश्यति पुस्तके, तत्सदृशं यदा अन्यत्र पदार्थं पश्यति तदा सः जानीतो अयं कबूतरः अस्ति। तर्हि कथं बोधः सञ्जातः? सः तु अनर्थकः अस्ति, किन्तु सादृश्येन सः बोधयति। गोः चित्रम् अस्ति, अथवा अत्र चित्रं कृतं इयं गौः, तो वस्तुतः तद् सा गौः नास्ति, तद् गोः चित्रम् अस्ति, किन्तु यदा सः बहिः गच्छति चेत् सः वदति इयं तु गौः अस्ति, किन्तु सः चित्रः तस्य वाचकः अस्ति वा? तच्चित्रं वाचकं नास्ति, किन्तु तत् सदृशम् अस्ति। अतः सदृशं पदार्थं दृष्ट्वा वास्तविकस्य पदार्थस्य बोधः भवति। अथवा कस्यचित् जनस्य वयं कस्यचित् जनस्य चित्रं दृष्टं, तत्र अधः लिखितम् आसीत् अयम् अस्ति अयं जनः। तर्हि यदा सः जनः समक्षम् आगच्छति चेत् वयं जानीमः ओ सः तु अयम् अस्ति। तर्हि तच्चित्रं तु वाचिकं नास्ति, तथापि बोधकम् अस्ति न वा? चित्रं दृष्ट्वा यः जनः अस्ति तस्य बोधः भवति न वा? किन्तु चित्रं तु वाचिकं नास्ति। तर्हि कथं बोधः भवति? सादृश्येन बोधः भवति। यथा सः जनः अस्ति तदाकारः एव अयम् इदं चित्रम् अस्ति, तस्मात् सादृश्येन बोधः भवति। अनुकरण स्थले इयमेव स्थितिः अस्ति। इदम् अनुकरणं चिह्नम् अस्ति केवलं। प्रयोगे यः भूधातुः अस्ति तस्य चित्रम् अस्ति इदं। चित्रं तु अर्थवत् न भवति। सादृश्येन केवलं बोधकं भवति। अतः अर्थवत् नास्ति। अर्थवत् नास्ति चेत् प्रातिपदिक संज्ञा न भवति। प्रातिपदिक संज्ञा न भवति चेत् विभक्तिः न भवति, किन्तु बोधकं तु अस्ति। बोधक शब्द ही होता है, लेकिन बहुत बार चेष्टा से भी अर्थ पता चल जाता है कि नहीं चल जाता। ऐसे बोल दिए तो चला गया आदमी, ऐसे कह दिए तो आ गया। तो चेष्टादिना अपि बोधा भवति न वा, किन्तु अस्य कः अर्थः? किन्तु सः संकेतेन अस्य अर्थम् अभ्युपगच्छति। तथैव अनुकरणम् अनुकार्यस्य बोधकं भवति सादृश्येन। अत्र तत्सदृशं चित्रं दृष्टं, तद्दृष्ट्वा वास्तविकं पदार्थं यदा पश्यति चेत् तस्य बोधः भवति, ओ इदं तु कबूतरः अस्ति, अयं गौः, इयं गौः अस्ति, अयं बिडालः अस्ति, एवं बोधः भवति, अयं मूषकः अस्ति। तो इदं किम् अस्ति? केवलं चित्रम् अस्ति। चित्रं तु कस्यापि बोधकं न भवति। नाम शक्त्या चित्रे शक्तिः अपि न भवति, लक्षणा अपि न भवति। शक्तिः कुत्र तिष्ठति? कस्मिंश्चित् शब्दे। चित्रे तु शक्तिः नास्ति। तो चित्रं, किन्तु चित्रमपि बोधकं भवति। तर्हि कथं बोधकं भवति? सादृश्येन। यः पदार्थः अस्ति पक्षी कबूतरः, तत्सदृशं चित्रं पुस्तके दत्तमस्ति। अतः तच्चित्रं दृष्टं, पुनः सः पक्षिः दृष्टः,
चेत् सादृश्येन तस्य बोधः भवति, ओ अयं कबूतरः अस्ति। तथैव अनुकरणम् अनुकार्यस्य चित्रं भवति। चित्रे शक्तिः न तिष्ठति, लक्षणा न तिष्ठति, केवलं सादृश्येन तद् बोधकं भवति, अतः बोधः जायते इति एकः पक्षः। तस्मात् अनुकरण अनुकार्ययोः मध्ये यदा अभेदः अङ्गीक्रियते तदा अनुकरणम् अर्थवत् न भवति, अतः तस्य प्रातिपदिक संज्ञा न भवति, ततश्च तस्मात् विभक्तिः न भवति। अनुकरण अनुकरणानुकार्ययोः मध्ये अभेद पक्षे अनुकरणस्य अर्थवत्वाभावात् प्रातिपदिक संज्ञा न भवति। यदा च अनुकरण अनुकार्ययोर्मध्ये भेदः अङ्गीक्रियते तदानीमपि अनुकरणम् अनुकार्यं बोधयति, किन्तु तत्र शक्तिः अङ्गीक्रियते। तदा यथा घट शब्दः शक्त्या घटार्थं बोधयति, पट शब्दः शक्त्या पटार्थं बोधयति, तथैव अनुकरणमपि शक्त्या अनुकार्यं बोधयति। तदा प्रातिपदिक संज्ञा भवति, तदा च विभक्तिः भवति, तदा भुवः इति प्रयोगः भवति। तस्मात् इदमपि वक्तुः विवक्षाधीनम् अस्ति। अनुकरण अनुकार्ययोः मध्ये वक्ता अभेद पक्षं स्वीकृत्य व्यवहारं कर्तुं शक्नोति, भेद पक्षं स्वीकृत्य व्यवहारं कर्तुं शक्नोति। जैसे देखिए, आप में से किसी ने गो कहा, माम कश्चित् पृच्छति किमुक्तम् अनेन, भवद्भिः गोः इति उक्तं, गो। अपरः न श्रुतवान् भवद्भिः किमुक्तं, स मां पृष्टवान् तेन किमुक्तं, तदा मया वक्तुं शक्यते गो इति उक्तवान्। तो गो इति निर्विभक्तिकः प्रयोगः मया कृतः, मया वक्तुं शक्यते गो शब्दम् उक्तवान्। सविभक्तिकः अपि प्रयोगः कर्तुं शक्यते। गो इति उक्तवान् एवमपि प्रयोगः कर्तुं शक्यते, विभक्तिः न कृता मया। भिन्न प्रकारेण अपि वक्तुं शक्यते गो शब्दम् उक्तवान्। तस्मात् मया भवतां शब्दस्यैव अनुकरणं कृतमस्ति, कारणं यः प्रश्नकर्ता अस्ति सः इदं ज्ञातुम् इच्छति भवद्भिः किम् उक्तम्।
स एवं चिन्तितवान् तेन मदर्थं कश्चित् अपशब्दः प्रयुक्तः अस्ति, अतः सः किमुक्तं तेन, तदा अन्यः कश्चित् वदति भो तेन अपशब्दस्य प्रयोगः न कृतः, सः तु गो इति उक्तवान्। तस्मात् गो इति उक्तवान्, गो इत्यत्र कापि विभक्ति नास्ति, तदानीमपि प्रयोगः साधुः अस्ति। अथवा वक्तुं शक्यते गो शब्दम् उक्तवान्, तदानीमपि प्रयोगः साधुः अस्ति। तस्मात् अनुकरण अनुकार्ययोः मध्ये यदा अभेदः भवति तदा अनुकरणात् विभक्तिः न भवति, यदा भेदः भवति तदा अनुकरणात् विभक्तिः भवति। उभयथा अपि प्रयोगः साधुः अस्ति। अतएव आचार्येण सूत्र निर्माण काले कुत्रचित् अनुकरणात् विभक्ति कृता अस्ति, कुत्रचित् अनुकरणात् विभक्ति नैव कृता। तेन जनानां बोधः भवेत् यत् अनुकरण स्थले उभयथा अपि प्रयोगः भवति। तो भेद पक्षे लिख लीजिए, अनुकरण अनुकार्ययोः मध्ये भेद पक्षे अनुकरणस्य अर्थवत्वात्। प्रातिपदिक संज्ञा भवति। एवं मुख्य रूपेण द्वौ प्रश्नौ वर्णसमाम्नाय विषये स्तः, तयोः मया निरूपणं कृतम्। अधुना सः वदति, अग्रे का पंक्ति अस्ति? लघु सिद्धांत कौमुदी अथवा सिद्धांत कौमुदी? आगच्छतु। विलम्बेन कथं? विलम्बेन कुत्र भोजनं? तर्हि विलम्बेन न आगन्तव्यम्। अधुना एतेषां सूत्राणां परिचयं वदति ग्रंथकारः। इति माहेश्वराणि सूत्राणि। का पंक्ति अस्ति? इति माहेश्वराणि सूत्राणि। जनानां संशयः संभवति, इमानि पाणिनीयसूत्राणि वा? कारणं सूत्राणि तु भगवता पाणिनिना विरचितानि सन्ति। तस्मात् आ इ उण् इति सूत्रमपि भगवता पाणिनिना विरचितं वा इति जनानां संशयः भवितुमर्हति। अतः परिचयं वदति। इति माहेश्वराणि सूत्राणि। माहेश्वराणि सूत्राणि सन्ति। माहेश्वराणि इत्यस्य महेश्वरेण रचितानि इति नार्थः, अपि तु महेश्वरात् आगतानि माहेश्वराणि। महेश्वरात् आगतानि माहेश्वराणि। महेश्वरात्
आगतानि माहेश्वराणि। एक वचन यदि विग्रह कर्तव्य तर्हि महेश्वरात् आगतम माहेश्वरम, महेश्वरात् आगतम माहेश्वरम। किंतु चतुर्दश सन्ति तर्हि बहुवचने प्रयोगः अस्ति। आ इ उण् इति माहेश्वरम सूत्रम, रीलृक् इति माहेश्वरम सूत्रम, एतानि चतुर्दश माहेश्वराणि सूत्राणि। अस्तु तर्हि एतेषां सूत्राणां प्रयोजनं किम्? किमर्थम् अत्र? कारणम् एतेषु सूत्रेषु तु वर्णानां परिचयः, वर्णाः सन्ति। वर्णाः तु अस्माभिः यदा अध्ययने अस्माकं प्रवेशः सञ्जातः तदानीमेव वर्णाः ज्ञाताः सन्ति। का, आ, इ, उ, रि, लृ, ए, ओ, ऐ, औ एते वर्णाः ज्ञाताः न सन्ति वा? ज्ञाताः एव सन्ति। तर्हि यः व्याकरणं पठिष्यति सः यदि तस्य वर्णज्ञानं नास्ति सः कथं व्याकरणं पठिष्यति? तर्हि वर्णज्ञानं तु अस्माकं पूर्वमेव सञ्जातम् अस्ति, तर्हि पुनः वर्णानाम् उल्लेखः अत्र कुतः? तर्हि वर्णज्ञानं भवतां भवेत् इति प्रयोजनं नास्ति। वर्णोपदेशस्य किं प्रयोजनं? वर्णानां ज्ञानं। तर्हि वर्णानां भवतां ज्ञानं भवेत् इति प्रयोजनं नास्ति। वर्णाः तु पूर्वतः एव ज्ञाताः सन्ति, किन्तु विशिष्टक्रमेण ज्ञाताः न सन्ति। पूर्वं येन क्रमेण ज्ञाताः सः क्रमः भिन्नः अस्ति। का, खा, गा, घा, अङ् एवं कवर्गः ज्ञातः अस्ति, किन्तु अत्र तु तथा नास्ति। अतः अत्र भिन्नक्रमेण वर्णानां भिन्नक्रमेण उपदेशः अस्ति। तेन किं सिद्ध्यति? तेन अनादि प्रत्याहाराः सिद्ध्यन्ति। अनादि 42 प्रत्याहाराः सन्ति। तेषां सिद्ध्यर्थम् एतेषां वर्णानाम् अत्र प्रयोगः कृतः अस्ति। तो एतेषां सूत्राणां प्रयोजनं किम् अस्ति? अनादि प्रत्याहार सिद्धिः। अनादि प्रत्याहार सिद्धिः। यथा आ, इ, उण् इति सूत्रमस्ति। अग्रे कुत्रचित् सूत्रे अण् इति प्रयोगः आगच्छति। तर्हि अण् पदस्य कः अर्थः? केनापि कोशेन तद् वक्तुं न शक्यते। अण् इत्यस्य कः अर्थः? भवन्तः यं कमपि संस्कृतशब्दकोशं पठन्तु, तेन अण् इति पदस्य अर्थः वक्तुं न शक्यते, तत्र लिखितः नास्ति। तर्हि अण् पदस्य अर्थज्ञानम् अनेनैव सूत्रेण भवति। प्रत्याहारेषु किं भवति? आदिवर्णस्य अन्त्यवर्णस्य च ग्रहणं क्रियते, तेन मध्ये ये वर्णाः सन्ति और प्रथमः यः वर्णः भवति तस्य बोधः भवति। एवं च अण् इत्यनेन आ, इ, उ इति त्रयाणां वर्णानां बोधः भवति। इयं प्रक्रिया पूर्वं या वर्णमाला पठिता तया न सिद्ध्यति। तत्र तु अण् इत्यस्य यदि व्याख्यानं कुर्मः तर्हि आ, इ, उ, रि, लृ, ए, ओ, ऐ, औ, ह न आ, इ, उ, ए, ऐ, ओ, औ, का, खा, गा, घा, ङ, चा, छा, जा, झा, या, टा, ठा, डा, ढा, ण अत्र पर्यन्तम् अण् भविष्यति। किन्तु अण् पदेन त्रयाणामेव बोधः इष्टः अस्ति। अतः अण् इत्यस्य ज्ञानम् अनेनैव सूत्रेण भवति। अक् यदि अस्ति, अक्
तर्हि अ इ उण् रि लृक्। तर्हि अ इ उ रि लृ। यः अन्तिमः वर्णः भवति तस्य ग्रहणं न भवति। तर्हि अक् इत्यनेन एतेषां पञ्चवर्णानां बोधः भवति। इक् इक् इति उच्यते चेत् इतः ग्रहणं कर्तव्यम्। इ उ रि लृ। इ उ उ रि लृ। उक् तर्हि उ रि लृ। तो एवं भगवतः पाणिनिना सूत्र निर्माण काले सूत्रेषु प्रत्याहाराणां प्रयोगः कृतः अस्ति। अल्पेन शब्देन अधिकार्थ प्रतिपादनाय। प्रत्याहार प्रक्रिया पूर्वं या वर्णमाला अस्माभिः पठिता अस्ति तया न संभवति। तस्मात् वर्णसमाम्नाये ते एव वर्णाः भिन्नक्रमेण उपदिष्टाः सन्ति। तेन अण अक इक अच हल रल बल इत्यादि प्रत्याहाराणां सिद्धि भवति। तेन द्वाभ्याम् अक्षराभ्यां बहूनां वर्णानां बोधः भवति। तेन अस्माभिः अल्पेन शब्देन अधिकार्थस्य प्रतिपादनं कर्तुं शक्यते। सभी शास्त्रों में ऐसी प्रक्रिया होती, चिन्ह होते हैं समझाने के लिए। कंप्यूटर में ऊपर चिन्ह ही तो रहते हैं आजकल, तो लिखा नहीं, उस पर कर्सर रखेंगे तो क्या अर्थ है वो लिखा, नहीं तो चिन्ह से हमको समझ जाना है कि इसका मतलब ये है, इसका मतलब ये है, इसका मतलब ये है। तो इस तरीके से संकेत के रूप में आचार्य ने प्रयोग किया। अक क्या है, अथवा जैसे हम लोग रिसर्च पेपर लिखते हैं, चाहे थीसिस लिखते हैं, तो जब फुटनोट वगैरह देते हैं तो एक पाणिनि लिखना तो पा लिख दिए बस। अब उसका पूरा अर्थ क्या है, तो संकेताक्षर सूची में उसको पूरा डिटेल में लिखना पड़ता है। तो उसी तरह से ये संकेत में अक अण का प्रयोग किया। आपका अण का अर्थ क्या है, तो आपको वर्ण समाम्नाय में जाना होगा। आचार्य ने अकः सवर्णे दीर्घा में अकः अक का प्रयोग किया है। अधुना अक इत्यस्य अर्थः कः अस्ति केनापि वक्तुं न शक्यते, कोशेन ज्ञातुं न शक्यते। तर्हि अस्माभिः वर्णसमाम्नाये द्रष्टव्यम्। जैसे ऐसे लिखते हैं, ब्रसु, ब्रसु इति लिखितमस्ति, अस्य कः अर्थः? तर्हि यदा संक्षेपाक्षर सूची निर्मीयते पृथक, तदा विवरणं दीयते ब्रह्मसूत्रम। पासु इति लिखितमस्ति, तर्हि पाणिनिसूत्रम। तथैव एवं संकेताः सन्ति। संकेतेन संक्षेपेण आचारेण वर्णानां प्रयोगः तत्र तत्र सूत्रे कृतः अस्ति। अधुना इक् इत्यस्य कः अर्थः? तर्हि यथा अस्माभिः शोधपत्रेषु यत्र संक्षेपेण किमपि लिखितमस्ति तस्य अर्थः कः, तर्हि संक्षेपाक्षरसूची द्रष्टव्या भवति। तथैव
यदा सूत्रेषु प्रत्याहारस्य प्रयोगः आगच्छति तदा तस्य ज्ञानाय वर्णसमाम्नाये अस्माभिः द्रष्टव्यम्। तर्हि एतेषां 14 सूत्राणाम् अथवा वर्णसमाम्नायस्य किं प्रयोजनमस्ति? तर्हि अणादि प्रत्याहाराणां सिद्धिः प्रयोजनम् अस्ति। अनादि प्रत्याहाराणाम् अर्थः अन्येन केनापि उपायेन ज्ञातुं न शक्यते। इस पुस्तक में तो लिस्ट नहीं दी है, लघु कौमुदी में लिस्ट दी हुई है। अक, इक, उक, अण, रल, बल, हल एवं यथा सल अस्ति। शल इत्यस्य कः अर्थः? तर्हि वयं वर्णसमाम्नायं पश्यामः। वर्णसमाम्नाय सूत्रमस्ति श, श, सर, हल। एवं च शल इत्यस्य अर्थः भवति श, श, स, ह। प्रत्याहारे किं भवति? प्रथमः वर्णः अस्ति ततः आरभ्य अन्तिमः वर्णः यत्र अस्ति तत्र पर्यन्तं गन्तव्यम्। प्रत्येकं सूत्रस्य यः अन्तिमः वर्णः अस्ति तस्य च परिगणनं न कर्तव्यम्। यत्र हलन्त आ इ उण् णकारस्य प्रत्याहारे गणना न कर्तव्या। रि लृक् ककारस्य प्रत्याहारे गणना न कर्तव्या। ए ओं ङकारस्य प्रत्याहारे गणना न कर्तव्या। ऐ औ चकारस्य प्रत्याहारे गणना। एवं लघुकौमुद्यां लिस्ट प्रदत्ता अस्ति, गृहं गत्वा भवन्तः तत्र पश्यन्तु। पुनः अभ्यासार्थम् एवं लिखितुं शक्यते। अच् अस्ति चेत् अच् विलिख्य ततः अग्रे आ इ उ रि लृ ए ओ। अच् हिंदी अन्य भाषासु यथा स्वरः इति उच्यते, अत्र अच् इति उच्यते। चत्वारि सूत्राणि सन्ति आ इ उण् रि लृक् ए ओं ऐ औच्। तो आ इ उण् इत्यस्य यः आकारः अस्ति ततः आरभ्य ऐ औच् इत्यत्र यः चकारः अस्ति तत्र पर्यन्तं ये वर्णाः ते सर्वेपि अजवर्णाः सन्ति। 9 वर्णाः सन्ति आ इ उ रि लृ ए ओ ऐ औ। हल प्रत्याहारे सर्वेपि व्यंजन वर्णाः आगच्छन्ति। ह य व रट् लण् य म ङ ण नम् झ भञ् घ ढ धश् ज व ग ड दश् ख फ छ ठ थ च ट तौ क प श ष स। एतेषु सूत्रेषु व्यंजन वर्णानाम् उपदेशः हल। हय इत्यत्र ह अस्ति, तस्मात् आरभ्य हल इति सूत्रस्य लकार पर्यन्तं हल प्रत्याहारः भवति। हल प्रत्याहारे सर्वेपि व्यंजन वर्णाः आगच्छन्ति। अच् प्रत्याहारे सर्वेपि स्वर वर्णाः आगच्छन्ति। अतः यदि व्यंजन वर्णानां विषये किमपि वक्तव्यमस्ति तर्हि हल इति लिख्यते चेत् हल इत्यनेन व्यंजन वर्णानां बोधः भवति। द्वाभ्याम् एव वर्णाभ्यां समेषां व्यंजन वर्णानां बोधः भवति। व्यंजन अत्रापि अधिकाः वर्णाः सन्ति। अन्य भाषासु व्यंजन और व्याकरणे किमस्ति हल। व्यंजन शब्दे अपि 1 2 3 4 5
1 2 3 4 5 6 7 8 अष्टौ वर्णाः सन्ति। अत्र तु अकारः अस्ति तर्हि त्रयः, अन्यथा द्वौ एव वर्णौ स्तः। द्वाभ्यां वर्णाभ्यां समेषां व्यञ्जनानां बोधः भवति, द्वाभ्यां वर्णाभ्यां समेषां अचवर्णानां बोधः भवति, और द्वाभ्याम् एव वर्णाभ्यां समेषां वर्णानां बोधः भवति। अल् आ इ उण् इत्यत्र अकारः अस्ति, ततः आरभ्य अन्तिमं सूत्रमस्ति हल्, लकारपर्यन्तम् अल् प्रत्याहारः भवति। अल् प्रत्याहारे सर्वेपि वर्णाः प्रविशन्ति। तर्हि समेषां वर्णानां विषये किमपि वक्तव्यमस्ति तर्हि अल् इति पदस्य प्रयोगं कुर्वन्तु, तेन समेषां वर्णानां बोधः भवति। तस्मात् लाघवेन अधिकार्थस्य ज्ञानं यथा भवेत् तदर्थं भगवता पाणिनिना प्रत्याहारस्य प्रक्रिया कल्पिता। प्रत्याहाराणां च ज्ञानं वर्णसमाम्नायेनैव सम्भवति, तस्मात् प्रत्याहाराणां ज्ञानाय वर्णसमाम्नायस्य ज्ञानम् अपेक्षितमस्ति, अन्यथा संक्षेपेण कार्यं न भविष्यति। कथंचित् चिन्तयन्तु, स्वर विषये व्यंजन विषये तो संक्षेपेण कार्यं संभवति, किन्तु अन्येषां वर्णानां कथनं कथं करिष्यामः? तदर्थं तु अक् विषये कार्यं वक्तव्यमस्ति, तर्हि अन्य भाषायाम् अक् विषये किं वदिष्यामः? माने आप लोग चाहे कोई भी ये कह सकता है कि स्वरों के लिए हम अच के लिए अपच कहते हैं, हम स्वर कहेंगे। हल के लिए व्यंजन कहेंगे तो हमारा भी तो बहुत बड़ा नहीं है, लेकिन स्वर के लिए हो गया, अच के लिए हो गया, व्यंजन के लिए हो गया। लेकिन इक, ई उ री ली का क्या नाम है दूसरी भाषा में? अच कहेंगे तो आ भी आ जाएगा। तो ई उ री ली इन चार अक्षरों का बोध कराने के लिए किसी भी भाषा में कोई भी संक्षिप्त पद नहीं है। अचों का बोध कराने के लिए स्वर शब्द है, हलों का बोध कराने के लिए व्यंजन शब्द है, लेकिन इक का बोध कराने के लिए क्या शब्द? एच। एच मतलब ए ओ ऐ औ, इसके लिए क्या शब्द है? तस्मात् यदि संक्षेपेण वर्णानां विषये किमपि वक्तव्यमस्ति चेत् तत् प्रत्याहार माध्यमेनैव वक्तुं शक्यते। प्रत्याहाराणां ज्ञानं च वर्णसमाम्नायं विना न संभवति। तस्मात् वर्णसमाम्नायस्य किं प्रयोजनम्? अनादि प्रत्याहार ज्ञानम्। ठीक है? तो एतानि माहेश्वराणि सूत्राणि सन्ति। एतेषां सूत्राणां प्रयोजनं किमस्ति? अनादि प्रत्याहाराणां ज्ञानम् एतेषां सूत्राणां प्रयोजनम् अस्ति। अधुना एकः प्रश्नः अस्ति। ह य व रट्। हा य व। अत्र हा हकारात् परः अकारः अस्ति। य अत्रापि यकारात् परः अकारः अस्ति। सर्वेषु वर्णेषु अस्ति। ह य व रट् लण्। लण् पुनः
य म ङ नम झ भय एवमेव अग्रे अपि सर्वत्र व्यंजन वर्णात् परः आकारः अस्ति न वा? किंतु अयम तो हा नास्ति, हा तो अयम अस्ति। एवं हा भवति। अयम तो हकाराकारः अस्ति। हा अत्र हकार आकार उभयोः समुच्चयः अस्ति। किंतु व्यंजनम तो केवलम इदम अस्ति। व्यंजनम इदम तो वर्ण समूहः अस्ति अयम। तर्हि भवद्भिः सर्वत्रैव अकारस्योच्चारणं किमर्थं कृतम्? कारणं वर्णः तु केवल हकारः, आकाररहितः यः हकारः अस्ति स एव व्यञ्जनम् अस्ति। इदम् अस्ति व्यञ्जनमात्रम्। इदं तु व्यञ्जनमात्रं नास्ति, स्वरसहितः अस्ति। तर्हि अत्र सर्वत्रैव अकारस्योच्चारणं किमर्थं कृतं? यथा स्वराणां स्वातन्त्र्येण प्रयोगः कृतः अस्ति। आ अत्र तु तेन सह कश्चित् व्यञ्जनवर्णः नास्ति। तर्हि यथा शुद्धस्वराणां भवद्भिः उल्लेखः कृतः अस्ति, तथैव केवल व्यञ्जनमात्रस्यैव उल्लेखः कर्तव्यः आसीत्। किन्तु व्यञ्जनेषु सर्वत्र अकारः संश्लिष्टः अस्ति। तर्हि तत्र अकारः किमर्थः इति प्रश्नः अस्ति। तर्हि उत्तरम् इदमस्ति, स्वराणां तु स्वातन्त्र्येण उच्चारणं सम्भवति। किन्तु व्यञ्जनानाम् अचं विना उच्चारणं किंचित क्लिष्टं भवति। एकस्य कथंचित् संभवति, किन्तु यदि वयम् एवं लिखामः ह य व र ट, तर्हि उच्चारणं किंचित क्लिष्टं स्यात्। अर्धमात्रिकस्य उच्चारणं किंचित क्लेशाय भवति। कदाचित् वयं ह्रस्वस्य उच्चारणं दीर्घवत् कुर्मः, दीर्घस्य च उच्चारणं ह्रस्ववत् भवति। अस्माकम् उच्चारणे प्रमादाः भवन्ति न वा? ऐसा नहीं हो सकता कि हम लोगों के उच्चारण में प्रमाद नहीं हो, तो उच्चारण भी सिखाना पड़ता है। उच्चारण भी जो है, गीता, भागवत, दुर्गा सप्तशती उच्चारण में दोष करते, इसलिए शुद्ध उच्चारण भी सिखाना पड़ता है। तस्मात् उच्चारणे क्लेशाः भवन्ति। अतः व्यञ्जनम् अर्धमात्रिकं भवति। जैसे नीरज इति मम नाम, तत्र अत्र नीरोज इति उच्चारणं क्रियते। अतः कश्चित् यदि पत्रं प्रेषयति चेत् सः एवम् आङ्ग्लभाषायां लिखति, NIROJ, किन्तु अशुद्धम् अस्ति। तस्मात् कदाचित् वयं ह्रस्वस्य उच्चारणं दीर्घवत् कुर्मः, दीर्घस्य उच्चारणं ह्रस्ववत् क्रियते। तालव्यस्य सकारस्य उच्चारणं कदाचित् दन्तेन क्रियते, दन्तस्य च तालु न क्रियते। एवम् उच्चारणे दोषाः भवन्ति।
तस्मात् केवल व्यञ्जनस्य उच्चारणं क्लिष्टम् अस्ति, किन्तु स्वरसहितः यदा व्यञ्जनवर्णः भवति तदा उच्चारणे सारल्यं भवति। व्यञ्जनानाम् उच्चारणविषये भाष्यकारः लिखति न पुनरन्तरेणाचं व्यञ्जनस्य उच्चारणमपि संभवति। न पुनरन्तरेणाचं व्यञ्जनस्योच्चारणमपि संभवति। अस्य अर्थः अस्ति अन्तरेण इत्यस्य अर्थः भवति विना। अन्तरेण इत्यस्य कः अर्थः? तस्मात् अस्य अर्थः अस्ति अचं बिना व्यञ्जनस्य उच्चारणम् अपि न संभवति। अचं बिना व्यञ्जनस्य उच्चारणम् अपि न संभवति। ठीक है, तस्मात् तर्हि भवन्तः वदिष्यन्ति तर्हि के आ इ उण् इत्यत्र नकारस्य उच्चारणं तु भवद्भिः क्रियते, तत्र तु अज नास्ति। अतः इदम् अर्थवाद वाक्यवद् अस्ति, नाम सारल्येन न संभवति। यदि अजरहित व्यञ्जनानां समुदायः कश्चिदस्ति चेत् तत्र उच्चारणे क्लेशः भवत्येव। अतः अचं बिना व्यञ्जनानाम् उच्चारणं सारल्येन न संभवति। तस्मात् आचार्यः तत्र तत्र सूत्रेषु सर्वत्रैव केवलं व्यञ्जनस्य यत्र प्रयोजनम् अस्ति तत्र व्यञ्जनम् अचा सह लिखति। अतः हकारादिषु अकारः उच्चारणार्थः। हा य वा र एते हकारादयः वर्णाः सन्ति। एतेषु वर्णेषु सर्वत्रैव अच अकारः अस्ति। तस्य किं फलम्? उच्चारणमात्रं फलम् अस्ति। व्यञ्जनस्य उच्चारणं सारल्येन यथा भवेत् तदर्थम् अकारः अस्ति। वर्णमाला में भी ऐसे ही है। बंग वर्णमाला जो है उसमें का ऐसा ही लिखा है ना आ के साथ, लेकिन वहाँ ये नहीं बताया जाता है। देवनागरी वर्णमाला लिखेंगे तो वहाँ पर भी जो बच्चों का आता है उसमें का, खा, गा आकार के सहित ही लिखा है, हलंत चिन्ह नहीं दिया रहता है वहाँ। लेकिन वहाँ ये बात नहीं बताई जाती कि आ क्यों लिखे। तो क्योंकि यहाँ जो है पाणिनि व्याकरण के विषय में भगवान पतंजलि लिख रहे हैं कि वर्णेन अपि अनर्थकेन न भवितव्यम। वर्णेन अपि अनर्थकेन न भवितव्यम। इस व्याकरण में एक वर्ण भी, एक मात्रा भी निष्प्रयोजन नहीं। इसलिए एक एक वर्ण के ऊपर वर्ण का प्रयोजन है। ये नहीं भी लिखते तो चलता, आपको भी प्रश्न नहीं होता मन में
लेकिन बताना है कि हा में जो आ है वो ऐसे ही नहीं जोड़ा गया है, उसका ये प्रयोजन है। तस्मात् प्रत्येकम वर्णस्य प्रयोजनम उच्यते। हकारादिषु अकारः उच्चारणार्थः। उच्चारणम हकारादिषु यः अकारः अस्ति तस्य प्रयोजनम् अस्ति उच्चारणम। व्यंजनानां सारल्येन उच्चारणं यथा स्यात् व्यंजनानाम् उच्चारणे छात्राणां क्लेशः न भवेत् तदर्थं तत्र तत्र अकारः अस्ति। एवं केवलं वर्ण समाम्नाय एव उच्चारणार्थम अच अकारः अस्ति इति न, अन्यत्रापि सूत्रेषु यदा केवल व्यंजन विषये किमपि वक्तव्यं भवति चेत् सः तत्र अच सहितमेव व्यंजनं लिखति। यथा एकं सूत्रमस्ति सुट् तिथो। किं सूत्रमस्ति? सुट् तिथो। अत्र ति अस्ति, ति इत्यस्य ति इति अर्थः नास्ति, अत्र तकारमात्रम् अपेक्षितः, तकारमात्रस्य प्रयोजनम् अस्ति। अतः ति इत्यनेन तकारस्यैव ग्रहणमस्ति। इकारस्य किम्, इकारः किमर्थमस्ति तत्र तर्हि उच्चारणार्थः। अतएव अस्य सूत्रस्य यदा भवन्तः गृहे गत्वा वृत्तिं पश्यन्तु, तत्र लिखितमस्ति तकार थकारयोः, तकार थकारयोः। तिथोः इत्यस्य अर्थः कः लिखितः अस्ति? तकार थकारयोः। ति इत्यनेन ता इत्यस्यैव ग्रहणमस्ति, था इत्यनेन था इत्यस्यैव ग्रहणमस्ति। अतः व्यंजनानाम् उच्चारणे किंचित् क्लेशः भवति। तस्य क्लेशस्य अपहाराय आचार्यः तत्र तत्र अच सहित व्यंजन वर्णं लिखति। तेन उच्चारणे सुलभता भवति। और व्याख्याने इदम् उच्यते अत्र यः अच वर्णः अस्ति सः उच्चारणार्थः अस्ति, तस्य अन्यत् किमपि प्रयोजनं नास्ति। तस्मात् ति इत्यनेन ता इत्यस्यैव ग्रहणं कर्तव्यं। तर्हि इकारः किमर्थं लिखितः? तर्हि उच्चारणे सौकर्यं यथा स्यात् तदर्थं लिखितः। शक्यते। इकारः किमर्थं? तर्हि इदमेव सूचितं यत् उच्चारणार्थं सर्वत्र अकारः एव देयः इति कश्चित् आग्रहः नास्ति। इकारः अपि दातुं शक्यते, उकारः अपि दातुं शक्यते। सर्वे अज्वर्णाः दातुं शक्याः सन्ति, किन्तु अन्ये द्विमात्रिकाः सन्ति, ए ओ ऐ औ। तर्हि द्विमात्रिकस्य लेखनं किमर्थं कर्तव्यम्? एक मात्रिकेन अचा यदि उच्चारणं संभवति चेत् द्विमात्रिकस्य उल्लेखः न कर्तव्यः। यथा सति यथा संभवं लाघवेन कार्यं कर्तव्यम्। अतः एवं स्थितिः अस्ति। तस्मात् वर्ण समाम्नाये हकारादिषु वर्णेषु यः अकारः अस्ति तस्य फलम् अस्ति उच्चारणम्, अन्यत् किमपि फलं नास्ति। हा इत्यस्य अर्थः लिखितम् एवं लिखितमस्ति, किन्तु तस्य अर्थः कः अस्ति? ठीक है। के प्रश्न? टीकायां सन्ति सर्वे प्रश्नाः।
टीकायां सर्वे प्रश्नाः लिखिताः सन्ति। हकारादिषु अकारः उच्चारणार्थः। लण् इत्यत्रापि लकारात् परः अपि अकारः अस्ति, सः उच्चारणार्थः नास्ति। सः इत्संज्ञकः अस्ति। तर्हि तस्य किं प्रयोजनं? तर्हि तस्य प्रयोजनमस्ति रा प्रत्याहार सिद्धि प्रयोजनमस्ति। लण् सूत्रे लकारात् परः यः अकारः अस्ति तस्य प्रयोजनम् उच्चारणं नास्ति, अपितु सः इत्संज्ञकः अस्ति। पुनः तस्य प्रयोजनम् अस्ति रा प्रत्याहारः। एवं स्थितिः अस्ति। सूत्राणां कः क्रमः अस्ति? ह य वा र ट लण्। अत्र एवं रा पुनः आ अनयोः मेलनेन रा प्रत्याहारः भवति। अस्य अर्थः भवति रा ला। तर्हि अस्मात् रेफात् आरभ्य अत्र अकार पर्यन्तं रा एवं प्रत्याहारः अस्ति। रा अत्र कः वर्णः गच्छति? रा पुनः ला। तर्हि लण् सूत्रे यः अकारः अस्ति तस्य इत्संज्ञां विना रा प्रत्याहारस्य सिद्धिः न सम्भवति। प्रत्याहारे अन्तिमः यः वर्णः भवति सः सर्वदा इत्संज्ञकः एव भवति। इत्संज्ञकेन वर्णेन विना प्रत्याहारः आदिवर्णः इत्संज्ञकः न भवति, किन्तु अन्तिमः वर्णः इत्संज्ञकः अपेक्षितः। तस्मात् रा इति प्रत्याहारस्य सिद्धिः लण् सूत्रस्थस्य अकारस्य इत्संज्ञां विना न सम्भवति। तस्मात् लण् सूत्रस्थः यः अकारः अस्ति सः इत्संज्ञकः अस्ति। तेन च रा प्रत्याहारस्य सिद्धिः भवति। एवं च एकं सूत्रमस्ति उरण रपरः। तत्र रा इत्यनेन रकार लकारयोः ग्रहणं भवति। अत्र अन्तिमः इत्युक्ते सूत्रे अन्तिमः भवेत् इति नापेक्षितम्। प्रत्याहारे यः रा इति प्रत्याहारे अन्तिमः अस्ति न, तस्मात् तद अन्तिमत्वम् आदाय अत्र प्रत्याहार व्यवस्था भवति। यथा इक्, अत्र तु इकारः आदि नास्ति, सूत्रे मध्ये अस्ति आ इ। तर्हि प्रत्याहारे यः आदि अस्ति स एव आदि स्वीक्रियते। सूत्रे सः मध्ये भवेत् इत्यत्र क्लेशः नास्ति। प्रत्याहारस्य यः अन्तिमः सः एव अन्तिमः अङ्गीक्रियते। ठीक है? ये तो रण कह सकते थे, ठीक है, लेकिन आचार्य ने रा का ही प्रयोग किया। हाँ, वही ऐसा क्यों किए? अब उसके विषय में लिखा ये है कि स्वतंत्रेच्छस्य महर्षेः नियंतुम अशक्यत्वात्। ग्रंथकार है
वो उस पर तो हम कुछ नियंत्रण नहीं कर सकते। उन्होंने रा का प्रयोग कर दिया तो हमको रा बनाना है। रण कर सकते थे, कोई समस्या नहीं थी। ठीक, थोड़ा सा वैचित्र के दृष्टिकोण से ऐसा उन्होंने प्रयोग किया। दूसरा मतभेद है, कोई लोग रा प्रत्याहार नहीं भी माने। ठीक है, तो इसलिए माने लण सूत्र का आकार इत्संज्ञक है, ये एक मत है, नहीं है ये दूसरा मत है। इसलिए ये प्रश्न यहाँ है कि एक लोग कहेंगे नहीं, रा प्रत्याहार का आचार्य ने प्रयोग नहीं किया, नहीं तो रण करते यदि उनको ऐसा करना होता तो। ठीक है, इसलिए लण भट्ट जो सिद्धांत कौमुदीकार हैं उनका मानना है कि रा प्रत्याहार है, इसलिए वो कह रहे हैं लण सूत्र में जो आकार है वो इत्संज्ञक है, किंतु अन्य न स्वीकुर्वन्ति। तस्मात् लण सूत्रस्था आकार इत्संज्ञकः अस्ति तेन रा प्रत्याहारस्य सिद्धि भवति इति एकं मतं। लण सूत्रस्था आकार इत्संज्ञकः नास्ति सः अपि उच्चारणार्थः अस्ति, रा प्रत्याहारः नैव अस्ति इति अपरं मतम्। ठीक है, तेन उरण रपरः इत्यत्र रा इत्यनेन द्वयोः ग्रहणं कथं भविष्यति, तर्हि तत्र वार्तिकं कृतम् अस्ति। उरण रपरः लपरश्च, रा इत्यनेन कुत्रापि लकारस्य ग्रहणं न भवति। यत्र लकारस्यापि ग्रहणम् अपेक्षितं तत्र लकारोपि वक्तव्यः। ठीक है, इसलिए उरण रपरः में ला के लिए अलग से वार्तिक बनाना पड़ा। ठीक है, जो रा प्रत्याहार नहीं मानते वो अलग से वार्तिक मानते। भट्टो जी दीक्षित ने सोचा रा प्रत्याहार से काम चला देंगे, तो उन्होंने ऐसा कह दिया। इसलिए इत्संज्ञक नहीं है, ये भी पक्ष है। येषाम अन्त्यः इतः, येषाम अन्त्यः इतः चतुर्दश सूत्राणां यः अन्तिमः अन्तिमः वर्णः अस्ति सः इत्संज्ञकः अस्ति। अ इ उण् अत्र यः नकारः अस्ति सः इत्संज्ञकः अस्ति। रि लृक् इत्यत्र यः ककारः अस्ति सः इत्संज्ञकः अस्ति। ए ओङ् इत्यत्र ङकारः अस्ति सः इत्संज्ञकः अस्ति। ऐ औच् इत्यत्र यः चकारः अस्ति सः इत्संज्ञकः अस्ति। तस्मात् प्रत्येकं सूत्राणां यः अन्तिमः अन्तिमः वर्णः अस्ति सः इत्संज्ञकः अस्ति। तर्हि इत्संज्ञा भवति तेन किं सिद्धं, तेन प्रत्याहाराणां सिद्धिः भवति। तत्त्वबोधिनी टीकायां यदि भवन्तः पठिष्यन्ति तत्र सर्वं लिखितमस्ति। अक् इत्यत्र आ इ उण् इत्यत्र णकारस्य इत्संज्ञा भवति तेन किं सिद्ध्यति, अण् प्रत्याहारः सिद्ध्यति। ऋल् ऋक् इत्यत्र ककारस्य इत्संज्ञा अस्ति तेन किं सिद्ध्यति, अक् प्रत्याहारः सिद्ध्यति, इक् प्रत्याहारः सिद्ध्यति, उक् प्रत्याहारः सिद्ध्यति। एवं प्रत्येकं सूत्राणाम् अन्तिमः अन्तिमः वर्णः इत्संज्ञकः अस्ति। एवं च तेन तेन वर्णेन तत्तत् प्रत्याहाराणां सिद्धिः भवति। ठीक, तत्त्वबोधिनी टीका में सब लिखा है। इससे एक, इस वर्ण से एक प्रत्याहार, इस वर्ण से दो प्रत्याहार, इस वर्ण से तीन प्रत्याहार, वो आप पढ़ सकते। ठीक, तो एतानि माहेश्वर सूत्राणि सन्ति, एतेषां प्रयोजनमस्ति प्रत्याहाराणां सिद्धिः। अत्र सूत्रेषु ये हकारादयः वर्णाः सन्ति तेषु यः अकारः अस्ति सः उच्चारणार्थः अस्ति, किंतु लण सूत्रे यः अकारः अस्ति सः इत्संज्ञकः अस्ति। पुनः प्रत्येकं सूत्राणां यः अन्तिमः अन्तिमः वर्णः अस्ति तस्य इत्संज्ञा विद्यते। इत्संज्ञायाः फलं च प्रत्याहारस्य सिद्धिः अस्ति इति वर्णसमाम्नायस्य सामान्य परिचयः अस्ति। ठीक, अधुना 15 क्षणात्मकः विरामः अस्ति, जलादिकं पीत्वा आगच्छन्तु।